नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविघ्नाय नमो बलविघ्नाय नमो बलाय नमो बलप्रदाय नमः सर्वभूतगणाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यः सर्वेभ्यो नमस्ते सर्वरूपेभ्यः तत्पुरुषाय महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो सत्योजातं वामदेवम् अघोरं तत्पुरुषम् ईशानेन पंच आननेन गन्धान्धारयित्वा गन्धद्वारान् दुरादर्श